ॐ शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्ति शान्ति शान्तिः। ॐ नमो ब्रह्मादिभ्यो ब्रह्मविद्या संप्रदायकर्तृभ्यो वंशर्षिभ्यो महद्भ्यो नमो गुरुभ्यः। सर्वोपप्लवरहितः प्रज्ञानघनः प्रत्यगर्थो ब्रह्मैवाहमस्मि ब्रह्मैवाहमस्मि। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। ॐ तपोभिक्षीणपापानां शान्तानां वीतरागिणां मुमुक्षूणामपेक्षोऽयम् आत्मबोधोऽभिधीयते। श्लोकतः उच्चारणं कुर्मः। अनण्वस्थूलमह्रस्वम् अनन्तस्थूलमस्त्वम् अदीर्घमजमव्ययम् अदीर्घमजमव्ययम् अरूपगुणवर्णाख्यम् अरूपगुणवर्णाख्यम् तद्ब्रह्मेत्यवधारयेत्। तद्ब्रह्मेत्यवधारयेत्। यद्भासाभासते भास्येर्यत्तु न भास्यते। भास्येर्यत्तु न भास्यते। येन सर्वमिदं भाति येन सर्वमिदं भाति तद्ब्रह्मेत्यवधारयेत्। तद्ब्रह्मेत्यवधारयेत्। प्रकरणेऽस्मिन् किं ब्रह्म तद्ब्रह्म इति अवधारयेत्। एतस्मिन् विषये एव एकैकं पृथक् पृथक् अंशम् उक्त्वा भगवत्पादाचार्यः सर्वान् बोधयति। जगति यत् किमपि विद्यमानमस्ति तत् ब्रह्म विहाय अन्यत् किमपि नास्ति। ब्रह्म विहाय अन्यत् किमपि नास्ति इत्युक्ते ब्रह्म एव अस्ति। ब्रह्म एव अस्ति इत्युक्ते ब्रह्मतः भिन्नं नास्ति।
ब्रह्मतः भिन्नं नास्ति एतस्य अर्थः एवमपि नास्ति यत् ब्रह्मतः अभिन्नम् अस्ति। यतः कार्यनाशे सति यदि अभिन्नम् अस्ति तर्हि कार्यनाशे कारणनाशः अपि भवति। उदाहरणं यथा यदि तन्तुः पटः, तन्तुः इति कारणं पटः इति कार्यं, द्वयोः मध्ये अभिन्नता अस्ति। यदि कार्यनाशः सति कारणनाशः अपि भविष्यति। पटः यदि दग्धः भवति तन्तुरपि दग्धं भविष्यति, दग्धः भविष्यति। अतः एवं प्रकारेण ब्रह्म परमात्मनः जगतः सर्वपदार्थैः सह अभिन्नता नास्ति। जगतः नाशे सति परमात्मनः नाशः न भवति। अतः एकं द्वितीयं परमात्मानं विहाय जगत् न संभवति। अतः परमात्मा जगत् रूपेण अस्ति इति यदा उच्यते तदा तस्य अर्थः एवं नास्ति परमात्मा एवं विनाशी रूपेण जातः अस्ति। जगति विद्यमानः सर्वः अपि पदार्थः परमात्मनः एव उत्पद्यते, परमात्मनि एव तिष्ठति, परमात्मनि एव लीयते। उत्पत्ति स्थिति लयः इति एतत्त्रयं माया द्वारा संभवति। माया शक्त्या, शक्तिः प्रभोः परमात्मनः एव। अतः जगति यत्किमपि अस्ति तत् परमात्मानं विहाय न संभवति, परमात्मनि एव तत् प्रतीयते। परं परमात्मानं विहाय न संभवति अर्थात परमात्मनः भिन्नं नास्ति इति उक्ते सति परमात्मनः अभिन्नम् अस्ति इत्यपि वक्तुं न शक्यते। यतः तेषां सर्वेषां पदार्थानां लयः भवति, विनाशः संभवति। तेषां विनाशेन परमात्मनः विनाशः। यदि एकमेव अर्थात परमात्मनः भिन्नं नास्ति अभिन्नम् अस्ति इति वदामः चेत् जगन्नाशे सति परमात्मनः नाशः इति अंगीकरणीयं भविष्यति तर्कदृष्ट्या। तथा नास्ति एव, तथा न संभवति, न च वेदाः वदन्ति न च शास्त्राणि वदन्ति। अतः एतदर्थमेव एतेषु कतिचन श्लोकेषु एतदेव वारं वारम् अत्र भगवत्पादाचार्यः सूचयति। यत् किमपि पश्यति, यत् किमपि अनुभवति, यस्य कस्यापि विषयस्य ज्ञानं भवति, यः कश्चनपि यः किंचनपि या काचनपि ज्ञानस्य विषयः भवति तत्सर्वं परमात्मानं विहाय अन्यः अन्यत् किमपि भवितुं नार्हति। तत्र सर्वत्र परमात्मा एव इति अवधारयेत्, तद्ब्रह्म इति अवधारयेत् इति वारं वारम् अत्र वदन्नस्ति। एतस्मात् पूर्वमपि उक्तम् एतत् यत् परमात्मा स्वरूपम् अस्ति तत् किं लघु स्वरूपम् अस्ति वा बृहत् स्वरूपम् अस्ति। लघु चेत् बृहत् चेत् कथमिति अर्थात परमात्मनः स्वरूपं न तु लघु अस्ति न तु बृहत् अस्ति। लघुतः अपि लघुतरं लघुत्तमं यत् चिन्तयितुं शक्नोति तत् परमात्मनः स्वरूपे एव तिष्ठति। बृहत्तरं बृहत्तममपि यत् किमपि चिन्तयितुं शक्नोति तदपि परमात्मनः स्वरूपे, तत्सर्वं परमात्मनि एव। अर्थात समग्रस्य ब्रह्माण्डस्य अधिष्ठानं तु परमात्मा एव अस्ति। अतः परमात्मा न च अणु न च स्थूलं न च ह्रस्वं न च दीर्घम्, अर्थात अणुतः परे
स्थूलतः परे, ह्रस्वतः परे, दीर्घतः परे, एतत् सर्वं यत्किमपि अणुत्वं, ह्रस्वत्वं, स्थूलत्वं, दीर्घत्वं यत्किमपि द्रष्टुं शक्नोति, अनुभवितुं शक्नोति, तत् सर्वं परमात्मनि एव अस्ति। अतः परमात्मा न तो अणु न तो स्थूलम इत्यादि रीत्या उक्तम। परमात्मनि जगति वयं वर्णम रूपम सर्वं पश्यामः, परमात्मनि न तथा किमपि, अतः अवर्णम अरूपम इत्यादि सर्वत्र उच्यते परमात्मा इति उक्त्वा अनन्तरं पुनः किम् उक्तम्? एतेषां सर्वेषां वस्तूनां एतेषु यत्किमपि सत्त्वम् अस्ति, यत्किमपि अस्ति तत्सर्वं परमात्मनः स्वरूपमेव अस्ति। अर्थात यथा सूर्यः, सूर्यस्य यः प्रकाशः अस्ति सः प्रकाशः परमात्मा एव अस्ति, परमात्मनः एव प्रकाशेन सूर्यः प्रकाशते। एवं यदि सूर्यस्य प्रकाशद्वारा चन्द्रमाः प्रकाशते तर्हि चन्द्रमसः अपि प्रकाशः सूर्यस्य प्रकाशेन दुच्यते। सूर्यस्यापि प्रकाशः यदि परमात्मनः अस्ति तर्हि चन्द्रमसः अपि प्रकाशः परमात्मनः एव अस्ति, तारकानां प्रकाशः परमात्मनः एव अस्ति। अग्निरपि सर्वेषामपि सर्वत्र प्रकाशरूपं यत् सत्त्वम् अस्ति, प्रकाशरूपता तु परमात्मनः एव अस्ति। एतस्मादेव सूर्यमपि यदा वयं सूर्यस्य उपासनां कुर्मः तदा तत्र सूर्यस्य उपासना समये सूर्यनारायणः साक्षात् नारायणस्य स्वरूपमेव वयं तत्र पश्यामः। पुनः सूर्यस्य वर्णनं कुर्मः चेत् नारायणस्य यत् स्वरूपम् अस्ति तदेव स्वरूपं सूर्यस्य वर्णने अपि भवति। ध्येयः सदा सवितृमण्डलमध्यवर्ती, तत्रापि पश्यामः चेत् नारायणस्यैव स्वरूपम् अस्ति, शङ्खचक्र गदा पद्मधारी एव इति उच्यते। एवं तात्पर्यं किमस्ति? प्रकाशरूपः प्रकाशकः यः सूर्यः अस्ति सः सूर्यः अपि नारायणः एव अस्ति। अर्थात् सूर्ये यत्किमपि सूर्यत्वं, प्रकाशकत्वं, प्रकाशरूपत्वम् अस्ति तत्सर्वं नारायणस्यैव अस्ति। एवम् उक्त्वा किमुक्तं? जगति सर्वमपि विद्यमानं यत्किमपि अस्ति तत्सर्वं परमात्मनः भिन्नं किमपि नास्ति, न च संभवति। यथा एतदुक्तं तस्य परमात्मनः भाषा एव अर्कादिः, अर्थात सूर्यः, चन्द्रमाः, तारकाः एते सर्वे प्रकाशन्ते, सर्वमिदं जगत् तस्मात् एव प्रकाशते। एतमेव अंशं कठोपनिषदि अपि किञ्चित् भिन्नरूपेण उच्यते। न तत्र सूर्यो भाति न चन्द्रतारकं, नेमा विद्युतो भान्ति कुतोऽयमग्निः इति। अर्थात तत्र तस्मिन् परमात्मनि परमात्मनः प्रकाशेन सर्वं प्रकाशते। परमात्मानं एते केऽपि प्रकाशयितुं न शक्नुवन्ति, न सम्भवन्ति, यतः तस्य प्रकाशः एव सर्वत्र वर्तते। अतः न तत्र सूर्यः भाति, सूर्यः तत्र तं परमात्मानं, परमात्मलोकं, ब्रह्मलोकं, परमात्मानं प्रकाशयितुं न शक्नोति। न चन्द्रतारकं, न च चन्द्रः, न च तारकाणि, नेमा विद्युतः, इमा विद्युत्, इयं विद्युत् अपि, तथा अग्निः कुतः प्रकाशेत? अग्निरपि न। एवं तस्य भाषा किमर्थम्? एतेषां सर्वेषां प्रकाशनं तस्य भाषा एव अस्ति, तस्य प्रकाशेन इति उक्तम्। एतमेव अंशं भगवद्गीतायां भगवान् श्रीकृष्णः अपि वदति। तस्य उद्धरणं भगवान् अत्र कुर्वन्नस्ति। अग्रिमश्लोकः। न तद्भासयते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम।
न तद्भासयते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तत्धाम परमं मम। न तत् भासयते सूर्यः न शशाङ्कः न पावकः यत् गत्वा न निवर्तन्ते तत् धाम परमं मम। तत् सूर्यः न भासयते, तत् न सूर्यः भासयते, एवमपि अन्वयं कर्तुं शक्नुमः। तत् तदर्थात् तत् परमात्मनः धाम परमात्मानं न सूर्यः भासयते न शशाङ्कः न पावकः। भासयते इति क्रियापदस्य अन्वयः सर्वत्र स्वीकरणीयः। तद् न सूर्यः भासयते, तद् न शशाङ्कः भासयते, तद् न पावकः भासयते इति। तद् न सूर्यः न शशाङ्कः न पावकः भासयते यत् गत्वा न निवर्तन्ते तत् मम परमं धाम इति अन्वयः। यत् इत्युक्ते तत् इति प्रतिपदमर्थं पश्यामः चेत् तत् तत् अर्थात् तत् ब्रह्म, तत् ब्रह्म, तत् ब्रह्म एव धाम, अतः ब्रह्म एव लोकः। यथा उच्यते स्वर्गलोकः, स्वर्गलोकः चेत् स्वर्गे देवादयः तिष्ठन्ति। इतोपि सत्यलोकः अस्ति यत्र ब्रह्मा प्रजापतिः, सः लोकः ब्रह्मलोकः अर्थात् सत्यलोकः इति उच्यते। एवं सर्वत्र यथा यथा उत्कृष्ट अपकृष्ट योनिनां स्थानमस्ति, कर्मस्थानमस्ति अथवा भोगस्थानमस्ति, तस्य तस्य लोकस्य नाम तदनुसारमस्ति। लोकः अपि लोक्यते भुज्यते इति लोकः अर्थात् भोगस्थानं सः लोकः। एवं ब्रह्म इति यथा स्वर्गलोके बहवः सन्ति, मर्त्यलोके बहवः सन्ति, पातालादिलोकेषु बहवः सन्ति, तथैव ब्रह्मलोकः तत्र ब्रह्माजी अस्ति। एतादृशः कश्चन लोकः एतस्य परमात्मनः लोकः इति न चिन्तनीयः, यतः परमात्मनि एव एते सर्वे लोकाः सन्ति। ब्रह्मलोकः अपि तस्मिन् परमात्मनि, तस्य ब्रह्मलोकस्य अपि अंतर्भूतता ब्रह्मांडे एव अस्ति। संपूर्णं ब्रह्मांडं परमात्मनि एव अधिष्ठितमस्ति। ब्रह्मांडस्य आधारः परमात्मा एव अस्ति। अतः सः यः परमात्मा तस्य विषये अत्र उच्यते, न तु प्रजापतेः ब्रह्मणः लोकस्य विषये इति चिन्तनीयम्। एतदर्थमेव शास्त्रेषु उच्यते आत्मलोकः। बृहदारण्यकेऽपि उच्यते येषाम् अस्माकम् अयमेव आत्मलोकः, ते वयम् अन्यलोकान् प्राप्य किं कुर्मः। आत्मलोकः, आत्मलोकः इत्युक्ते आत्मनः 14 ये लोकाः सन्ति, तेषु लोकेषु कुत्रचित् एकः अन्यः लोकः इति तद् न। आत्मलोकः इत्युक्ते साक्षात् चिद्घन परमात्मा एव सर्वत्र विद्यमानः अस्ति, तदेव लोकः इत्युक्ते परमात्मा प्राप्तिः, आत्म प्राप्तिः। अत्र एतस्य लोकस्य प्राप्तिः नाम आत्म प्राप्तिः, तदेव ब्रह्म ज्ञानेन संभवति इति।
अतः तद तद इत्युक्ते तत् धाम, तद्धाम इत्युक्ते तदात्मलोकः परमात्मलोकः। तस्य परमात्मलोकस्य प्रकाशनं न सूर्यः करोति, सूर्यः न भासयते, अर्थात स्वयं प्रकाश। एतस्य अर्थः एवं नास्ति सूर्यप्रकाशः एव नास्ति, सूर्ये विद्यमानः प्रकाशः परमात्मनः एव अस्ति। उदाहरणं यथा रात्रौ प्रकाशार्थम् अस्माभिः दीपाः स्थाप्यन्ते। कदाचित् लघुदीपः अस्ति, कदाचित् महादीपः अपि भवितुमर्हति। यथा रात्रौ क्रीडां कर्तुं स्टेडियम् इत्यादिषु बहुदीपानां स्थापनं कुर्वन्ति, अर्थात दिने यथा प्रकाशः भवति तथा ते प्रकाशं रात्रौ प्राप्नुवन्ति। तत्र महादीपाः स्थापिताः चेदपि सूर्यस्य आगमनानन्तरं, सूर्योदयानन्तरं, प्रातः कालः यदा भवति तदनन्तरं ते दीपाः, तेषां प्रकाशः तत्र अस्ति चेदपि नास्ति इतिवत् भवति। यतः महाप्रकाशः तु एतेषां सर्वेषां दीपानाम् अपेक्षया सूर्यस्यैव महाप्रकाशः अस्ति। अतः तस्मिन् महाप्रकाशे एते सर्वे प्रकाशाः अभिभूताः भवन्ति। अभिभूताः भवन्ति इत्युक्ते सः प्रकाशः तस्मिन् प्रकाशे लीनः भवति। एवं परमात्मनः प्रकाशः अस्ति। परमात्मा सर्वत्र अस्ति, सर्वत्र सर्वव्यापकः परमात्मा, प्रकाश रूपेण परमात्मा, तस्मिन् प्रकाशे सर्वेषां प्रकाशः अभिभूतः, अथवा सर्वेषां यः प्रकाशः अस्ति सः प्रकाशः तु परमात्मनः एव अस्ति। परिच्छिन्न रूपेण तत्र प्रकाशते, तत्र तत्र इति अवगन्तव्यम्। अतः तद् परमात्मनः धाम, मम यत् परमं धाम अस्ति तद् तद् मम परमं तद्धाम, तद् यत् मम परमं धाम अस्ति तद्धाम न सूर्यः प्रकाशयते, सूर्यः न भासयते, न च शशाङ्कः, शशाङ्कः इत्युक्ते चन्द्रमाः अपि न प्रकाशते न भासयते, न च पावकः, पावके अपि न च तत्सामर्थ्यम्। एतेषु एकस्मिन्नपि अथवा सर्वे मिलित्वा अपि तं प्रकाशयितुं न शक्नुवन्ति तत्परमात्मानं। पुनः यद् गत्वा, यदर्थात् यत् परमात्मनः धाम परमात्मानं प्राप्य, गत्वा प्राप्य एकवारम् आत्मबोधः भवति। आत्मबोधानन्तरम् अहं ब्रह्मास्मि इति बोधानन्तरं पुनः जीवत्वं, जीवभावना एतत् सर्वं कदापि न संभवति। यदि आत्मबोधानन्तरं पुनः अहं जीवः, अहं मनुष्यः, मम मरणं भविष्यति, अहं जन्म प्राप्स्यामि इति अस्ति चेत् आत्मबोधानन्तरं पुनः जीवस्य प्राप्तिः इत्युक्ते तद्धाम गत्वा पुनरागमनम्। अर्थात् भगवद्गीतायां किमुच्यते? आब्रह्म भुवनान् लोकाः पुनरावर्तिनोर्जिनः, पुनरावर्तिनः हे अर्जुन इति उच्यते खलु। अतः आब्रह्म भुवनान् इत्युक्ते सर्वेपि लोकाः, इतः आरभ्य ब्रह्मलोकपर्यन्तं सर्वे लोकाः पुनरावर्तिनः सन्ति। इत्युक्ते कश्चन स्वर्गं गच्छति चेत् प्रत्यागच्छति पुण्यं समाप्य भोगं कृत्वा, तथैव कश्चन यदि ब्रह्मलोकमपि गच्छति सोऽपि पुनरागमिष्यति।
परंतु तत्र किंचित ब्रह्माजी स्व आयुष्य समाप्ति समये शतं वर्षाणि यदा ब्रह्मणः भवन्ति आयुष्यं भवति तदा ब्रह्मा तत्र ब्रह्मलोकं प्राप्य ब्रह्मलोके विद्यमानाः ये जीवाः सन्ति जीवात्मानः तान् सर्वान् उपदिशति ब्रह्मात्मैक्यं बोधयति ते सर्वे महातपस्विनः शास्त्रज्ञाः महाज्ञानिनः तेषां ज्ञानमस्ति परमात्मनः आत्मनः अनात्मनः ते सर्वं तेषां सर्वेषां इति सर्वमपि जानन्ति आत्मनः अपि ज्ञानमस्ति परमात्मनः ज्ञानमस्ति इत्युक्ते जीवात्मा परमात्मा अनात्मनः अपि बोधः अस्ति तथापि किंचित मनसि लालसा इच्छा कामना यत्किमपि स्यात् एतस्मात् कारणात् ते ब्रह्मलोकं प्राप्तवन्तः तत्र यदि पुनः ब्रह्मलोके भुक्त्वा तत्सुखं प्राप्य यदि कामनाः समाप्ताः सन्ति तदा ऐक्यबोधः संभवति यथा एतस्मिन् लोके अस्माकं शास्त्राणि उपदिशन्ति वेदाः उपदिशन्ति आत्मबोधः प्राप्यते परन्तु यदि कामनाः न समाप्ताः ज्ञानानन्तरं बोधानन्तरमपि यदि किञ्चिदपि इच्छा तृष्णा मनसि अस्ति तर्हि तत् तृष्णापूर्त्यर्थम् अस्माकं पुण्यानि फलं दास्यन्ति परमात्मा तत् फलं दातुं बद्धः अस्ति दास्यति एव यदि कामनाः पूर्णाः सन्ति तर्हि इतः एव मुक्ति सद्यो मुक्ति इति उच्यते एवं तत्र गत्वापि यदि किंचित् इतोपि यदि कामनाः सन्ति तर्हि तेषां ब्रह्मात् जीव ब्रह्म ऐक्यबोधः न संभविष्यति अतः ते प्रत्यागमिष्यन्ति येषां कामनाः न स्युः समाप्ताः तत्र ब्रह्मणः महावाक्य बोधे सति ते महावाक्यं बुद्ध्वा अर्थात जीवस्य परमात्मनः ऐक्यं बुद्ध्वा ते मुक्ताः भविष्यन्ति ऐक्यबोधेन महावाक्यबोधेन श्रवणेन एवं इति भेदः अन्यलोकानाम् अपेक्षया अतः ब्रह्मलोकतः द्विधा गतिः अस्ति एकं तु ब्रह्मलोकं प्राप्य ब्रह्मलोके एव देहः गच्छति ब्रह्मलोकदेहः अतः विदेह मुक्तिः तत्र भवति अन्यथा ते पुनः लोकान् प्राप्नुवन्ति स्वस्वकर्मानुसारं यादृश कर्माणि तेषां पूर्वकृतानि तादृशलोकस्य प्राप्तिः तेषां भवति अत्र यदि ब्रह्मलोकं प्राप्तवान् इति एतस्मिन् श्लोके अर्थं चिन्तयति चेत् तदा अर्थः न घटते अत्र किमुच्यते मम धाम प्राप्य न पुनरागच्छन्ति यद्गत्वा न निवर्तन्ते अर्थात पुनः जन्म मरणम् इत्यादिकं तेषां न भवति अतः एतद् धाम इत्युक्ते चैतन्य घन परमात्मनः धाम इति अर्थात परमात्म स्वरूपम आत्मस्वरूपम बुद्ध्वा ते पुनः न आगच्छन्ति न निवर्तन्ते इति एतत् परमधाम इत्युक्ते अन्यानि अपि धामानि सन्ति सर्वेषामपि ईश्वराणामपि एकैकं धाम अस्ति भक्ति द्वारा प्राप्यते अथवा भक्ति ज्ञान संयुक्तं चेत् प्राप्यते भक्ति ज्ञान संयुक्तम् इत्युक्ते ईश्वरस्य ज्ञानमपि अस्ति ईश्वरस्य भक्तिरपि अस्ति इति यथा साकेतलोकः वैकुण्ठलोकः साकेतलोकः इत्युक्ते रामस्य लोकः वैकुण्ठलोकः इत्युक्ते विष्णोः लोकः गोलोकः इत्युक्ते कृष्णस्य लोकः एवं गोलोकधाम वैकुण्ठधाम साकेतधाम अथवा कैलासं प्राप्नुवन्ति शिवस्य धाम अथवा ब्रह्मलोकं प्राप्नुवन्ति इति सर्वेषां महादेवानां लोकाः
स्वर्गादिलोकः स्वर्गलोकोऽपि अस्ति। स्वर्गलोकः स्वर्गलोकविषये तु वयं बहु श्रुत्वा वारं वारं श्रुत्वा जानीमः। एवम् एते सर्वेपि लोकाः कीदृशाः सन्ति? यद् गत्वा निवर्तन्ते, तत्र गत्वा पुनः पुनरावृत्ति अस्ति। परन्तु परमात्मनः लोकः इत्युक्ते तस्य निर्गुण निराकारस्य परमात्मनः बोधः एव वास्तविकबोधः अस्ति। सः एव निर्गुण निराकारः परमात्मा, सगुण साकार परमात्मा, तथैव तस्य एव सगुण साकारस्य परमात्मनः एतत् सम्पूर्णं ब्रह्माण्डं। तस्मिन् एव ब्रह्माण्डे एकैक उपाधि रूपेण विद्यमानं सर्वमपि जड़चेतनं जगत् तत्सर्वं तस्य एव सगुण साकारस्य परमात्मनः स्वरूपम्। अतः अहं तस्य एव सगुण साकारस्य स्वरूपम् इति बोधः। सः सगुण साकार परमात्मा सैव निर्गुण निराकार परमात्मा एव इति बोधः। अन्ततो गत्वा अहं तदेव इति बोधः। एतदेव जीवात्म अथवा जीव परमात्म अथवा आत्म परमात्मनोः ऐक्यं भवति। इत्युक्ते जीवः ईश्वरः परमात्मा च तद यत् ब्रह्म चिद्घन परमात्मा तदैक्यमिति भवति। एतदेव ऐक्यम्, एतदैक्यं प्राप्तम्, एषः बोधः प्राप्तः चेत् तदेव अस्ति परमात्मनः धाम। तद्धाम गत्वा न निवर्तन्ते, अर्थात पुनः जन्म मृत्योः तस्य चक्रं न भवति, न परिवर्तते इति अर्थः। इदानीं अर्कादीनां प्रकाशनम्, अर्थात सूर्यस्य अर्कस्य प्रकाशनं, चन्द्रस्य प्रकाशनं, तारकाणां प्रकाशनम् इति एतद् अर्कादीनां प्रकाशनं। तत् ब्रह्म, तत् कथं ब्रह्म इति बोधयितुम् अत्र अग्रिमश्लोकस्य आरम्भः क्रियते। उच्चारणं कुर्मः। स्वयमन्तर्बहिर्व्याप्य स्वयमन्तर्बहिर्व्याप्य भासयन्नखिलं जगत् भासयन्नखिलं जगत् ब्रह्म प्रकाशते वह्निः ब्रह्म प्रकाशते वह्निः प्रतप्ताय सपिण्डवत् प्रतप्ताय पिण्डवत् स्वयमन्तर्बहिर्व्याप्य भासयन्नखिलं जगत् ब्रह्म प्रकाशते प्रतप्ताय पिण्डवत् स्वयं अन्तः बहिः व्याप्य भासयन् अखिलं जगत् ब्रह्म प्रकाशते वह्नि प्रतप्ताय स पिण्डवत्। एकपदमस्ति। अन्वयं पश्यामः। अन्तिमं पदं स्वीकुर्मः। वह्नि प्रतप्ताय स पिण्डवत् ब्रह्म स्वयं अन्तः बहिः व्याप्य अखिलं जगत् भासयन् प्रकाशते। अन्वयः एतत् ब्रह्म एव अखिलं जगत् प्रकाशयते। तात्पर्यमस्ति। कथं प्रकाशते? सामान्यतः वयं यदा प्रकाशनं कुर्मः, यथा दीपं प्रकाशयामः, यदि घृतदीपम् अस्ति, तैलदीपम् अस्ति, तर्हि अग्निना तत् प्रज्वालयामः।
तदा तस्य उपरितनभागः यत्र अग्निः अस्माभिः अग्निस्पर्शः क्रियते सः भागः ज्वलति तस्मात् प्रकाश्यते। अथवा विद्युद्दीपाः सन्ति, तत्र अस्माभिः विद्युद्दीपः स्थापनीयः भवति, तस्य काचित् व्यवस्था प्रकल्पिता अस्ति, विद्युत् अपि वर्तते, पिञ्जं नुण्मः दीपः प्रकाशते। एवं भिन्न भिन्न रूपेण प्रकाशनं वयं पश्यामः। किं परमात्मा एवमेव प्रकाशते वा? ब्रह्म परमात्मा एतेषां सूर्यादीनाम् एवमेव प्रकाशनं करोति वा? अथवा तारकाः सन्ति अथवा चन्द्रमाः अस्ति, चन्द्रमसि प्रकाशनं कथं भवति? सूर्यस्य प्रकाशः चन्द्रमसि स्पृशते, चन्द्रमसं स्पृशते अर्थात् चन्द्रमसि प्राप्नोति, सः एव प्रकाशः पुनः अन्यत्र परावर्त्य अन्यान् प्रकाशयति। सूर्यस्यैव प्रकाशः तारकानि प्रकाशयति। ते तारकाः सूर्यस्य अन्य दिशि अर्थात् यस्मिन् स्थाने सूर्यस्य दर्शनं न भवति तत्र सूर्यस्य प्रकाशः तारकानां माध्यमेन आगच्छति अथवा चन्द्रमसः माध्यमेन आगच्छति। यथा चन्द्रमसः प्रकाशनं तारकानां प्रकाशनं सूर्यः करोति, किं तथा ब्रह्म परमात्मा एतेषां प्रकाशनं करोति वा? न तथा, एतेषां प्रकाशनं न तथा। अर्थात् ब्रह्म परमात्मा यथा सूर्यः तथा सूर्यः अस्ति तस्मादपि उपरि स्थित्वा प्रकाशनं करोति, तस्मात् सूर्यः प्रकाशते, पुनः सूर्यः अन्यान् प्रकाशयति। एवं रीत्या ब्रह्म परमात्मनः प्रकाशन कार्यं नास्ति इति सम्यक् बोद्धव्यम्। अतः वारं वारम् उच्यते ब्रह्म परमात्मा सर्वव्यापकः। सर्वव्यापकः अस्ति चेत् एवं कल्पना निरर्थका एव अस्ति। का कल्पना? यत् ब्रह्म परमात्मा यथा सूर्यः उपरि प्रकाशनं करोति तस्मात् प्रकाशात् अधः अन्यत्र विद्यमानाः चन्द्रादयः प्रकाशन्ते, अतः सूर्यः अस्ति तस्मादपि उपरि परमात्मा ब्रह्म अस्ति प्रकाशनं करोति इति कल्पना। इति कल्पनां न करोति चेदपि अन्याः कल्पनाः तु वयं कुर्मः। अहं यदि पृच्छामि अथवा वयं यदा किमपि वदामः, उदाहरणं यथा कश्चन वदति पश्यतु यत्किमपि भवतु परमात्मा तु सर्वं जानाति एव, तदा परमात्मा कुत्र अस्ति? परमात्मा सर्वं जानाति इति उपरि अङ्गुलिनिर्देशं कुर्मः। परमात्मा सर्वं जानाति अथवा सः पश्यति, परमात्मा पश्यति इति कृत्वा वयम् उपरि पश्यामः। अर्थात् परमात्मा कुत्र अस्ति? उपरि अस्ति। यथा स्वर्गलोकः उपरि तस्मादपि उपरि इति विचिन्त्य वयं परमात्मा उपरि इति वदामः। भवतु सगुण साकारादि देवानाम् एकं किमपि स्थानं वयं कल्पयामः, तत्र सः तस्य वासः इति कल्पयामः इति धिया वदामः। परन्तु यदि सर्वव्यापकः परमात्मा अस्ति तर्हि उपरि इति दृष्ट्वा वदामः, अधः नास्ति वा? यत्र वयं स्मः तत्र नास्ति, सर्वव्यापकः कथं भवति? यदि सर्वव्यापकः परमात्मा सूर्यस्य प्रकाशनं करोति चेत्, चन्द्रमसः प्रकाशनं करोति चेत्,
तारकाणां प्रकाशनं करोति चेत् जगतः प्रकाशनं करोति चेत् किम् उपरि गत्वा स्थित्वा प्रकाशनं करिष्यति तर्हि यदि सः उपरि गमिष्यति तर्हि अधः परमात्मा कथं भविष्यति परमात्मा उपरि अधः कर्तुमेव न शक्नोति इत्युक्ते परमात्मा एव ठोस अस्ति सर्वत्र अस्ति तथा अस्ति येन सः इतस्ततः कर्तुमपि न शक्नोति इतस्ततः कर्तुं स्थानम् आवश्यकं खलु यदि अन्यत् स्थानम् अस्ति तर्हि तस्मिन् स्थाने परमात्मा नास्ति यदि परमात्मा नास्ति तर्हि सर्वव्यापकः कथं भविष्यति सर्वव्यापकः परमात्मा इति कथने सति अस्माभिः इति उक्ते सति अवगन्तव्यं यत् परमात्मानं विहाय किञ्चिदपि स्थानं कुत्रापि कल्पयितुं न शक्यते अतः परमात्मा एवमपि भवितुं न अर्हति ब्रह्माण्डम् एवं भवितुम् अर्हति पृथिव्याः कम्पनं भवितुम् अर्हति सूर्यस्य गमनागमनं भवितुम् अर्हति परन्तु परमात्मनः एतत् किमपि न सम्भवति एवं सर्वव्यापकः परमात्मा एवं सर्वव्यापकः परमात्मा यदि समग्रस्य ब्रह्माण्डस्य प्रकाशनं करोति तद्भासा सूर्यः अर्कादि प्रकाश्यते इति उक्तं सूर्यस्य सूर्यादीनां सर्वेषां प्रकाशनं करोति चेत् कथं करोति न तथा करोति यथा दीपानां दीपं वयं ज्वालयामः तद्वत् नास्ति कथम् इति अतः तस्य प्रथमं दृष्टान्तं पश्यामः दृष्टान्तं ददाति वह्नि प्रतप्त आयस पिण्डवत् वत् इति प्रत्ययः सदृशार्थे अस्ति तद्धित प्रयोगः अस्ति तद्वत् अर्थात कीदृशं तद्वत् अर्थात कीदृशं आयस पिण्डवत् आयस पिण्डम् इत्युक्ते आयस इत्युक्ते लौहः लौहपिण्डः लौहस्य कश्चन पिण्डः पिण्डः इत्युक्ते पिण्डः पिण्डः इत्युक्ते गोलाकारः अपि भवितुमर्हति अथवा अनियताकारः अपि भवितुमर्हति यः कोऽपि आकारः भवतु पिण्डः इत्युक्ते पिण्डः पिण्डः आयसपिण्डवत् इत्युक्ते यथा लौहगोलः अयोगोलः अयोपिण्डः इदानीम् अयोपिण्डः अस्ति सः अयोपिण्डः तप्तः तप्तः इत्युक्ते अत्युष्णः कथम् अत्युष्णः उदाहरणं यथा वयं पाकशालायां चायं कर्तुम् एकं पात्रं स्थापयामः कुत्र चुल्ल्याः उपरि या कापि चुल्ली भवतु अनिलचुल्ली भवतु अथवा विद्युत् चुल्ली भवतु चुल्ल्याः उपरि एकं पात्रं स्थापयामः पात्रे जलं स्थापयामः इदानीं जलम् उष्णं भविष्यति वा न भविष्यति यदि जलम् उष्णं भविष्यति तर्हि तत्पात्रम् उष्णं भविष्यति चेत् जलम् उष्णं भविष्यति अतः जलम् उष्णम् अस्ति कस्मात् पात्रम् उष्णम् अस्ति पात्रम् उष्णम् अस्ति कस्मात् पात्रम् उष्णम् अस्ति कस्मात् अग्निः अग्नेः अग्निः उष्णम् अस्ति अग्निः उष्णमेव भवति अग्निः तत्र अग्निस्पर्शः अस्ति अग्निः अग्नेः तु स्वभावः एव अस्ति औष्ण्यं यदि अग्नौ उष्णता नास्ति चेत् अग्निः इति न उच्यते एव स्वभावः एव अस्ति उष्णम् अतः अग्निस्पर्शः अग्निस्पर्शं प्राप्य पात्रं चायपात्रम् उष्णं चायपात्रस्य स्पर्शं प्राप्य यतः चायपात्रे एव किमस्ति जलं जलमपि उष्णम्
अवगतम् एतत्? अतः अग्निस्पर्शद्वारा यदि अयोगोलः अग्निस्पर्शं प्राप्नोति तदा तत् अयोगोलः यथा अग्नि तप्तः तथैव अग्निस्पर्शं प्राप्य अयोगोलः अपि तप्तः। इदानीं शब्दं पश्यतु, वह्निः प्रतप्तायस पिण्डवत्। वह्निः, वह्निः इत्युक्ते अग्निः। अग्नेः स्पर्शं प्राप्य प्रतप्तः, प्रकर्षेण तप्तः, अर्थात अत्यंतं तापं प्राप्य अत्यंतं तप्तं। किं तद? आयसपिण्डम्। अयोगोलः अत्यंतं तप्तः। यदा अत्यंतं तप्तः भवति तदा सः अयोगोलः कुत्र कस्मिन् भागे उष्णः अस्ति? अधः उष्णः अस्ति वा नास्ति? उपरि उष्णः अस्ति वा नास्ति? वामभागे, दक्षिणभागे, मध्ये? सः अयोगोलः प्रकाशते। यदा प्रकाशते तदा कस्मिन् भागे प्रकाशते? सर्वत्र प्रकाशते। सर्वत्र प्रकाशते। तस्य उष्णता, प्रकाशता कुत्र भवति? समग्र पिण्डे भवति। समग्रे पिण्डे तस्य उष्णता, प्रकाशता भवति। यथा तप्तायस्य पिण्डः सर्वत्र प्रकाशते इत्युक्ते न तु दीपवत् दीपशिखायां, दीपशिखा द्वारा, परंतु सर्वत्र। एवमेव ब्रह्म परमात्मा वह्नि प्रतप्त आयस पिंडवत् ब्रह्म परमात्मा स्वयं अंतः बहिः व्याप्य। यथा अग्निः आयसः लौहस्य अन्तः बहिरपि, तस्मात् बहिरपि सर्वत्र व्याप्य तत्पिंडं प्रकाशयति अथवा उष्णम् इति भावयति। सर्वत्र दाहकत्वं सर्वत्र अस्ति, विद्यते। तद्वत् स्वयं ब्रह्म परमात्मा समग्र ब्रह्मांडे सर्वत्र, सूर्यः चेत सूर्ये, चंद्रमाः चेत चंद्रमसि, तारकाः चेत तारकेषु, अथवा समग्रम अपि यत्किमपि तत्सर्वं प्रकाशते। हाँ, किंचित भेदः अस्ति। अग्निः केवलम् उष्णतां कर्तुं शक्नोति अथवा केवलं प्रकाशनं कर्तुं शक्नोति। परमात्मा चैतन्यताम् आनयति। तस्मिन् चैतन्ये प्रकाशनं सर्वमपि अस्ति। यतः परमात्मा न केवलं प्रकाशरूपः अस्ति, परमात्मा सत्स्वरूपः अस्ति, चित्स्वरूपः अस्ति, आनन्दस्वरूपः अस्ति। सत्स्वरूपता इत्युक्ते सर्वत्र सर्वदा सर्वकालेषु विद्यमानता। चित्स्वरूपता इत्युक्ते प्रकाशस्वरूपता, तदेव ज्ञानस्वरूपता इति उच्यते। आनन्दस्वरूपता इत्युक्ते सुखस्वरूपता। अतः तेषु सर्वेषु पदार्थेषु परमात्मनः सर्वस्वरूपस्यापि अभिव्यक्तिः भवति। अतः आत्मबोधे सति न कश्चनपि दुःखी अथवा इदानीं सुखी इति न भवति, यतः स्वयमेव सुखसागरः इति। अतः स्वयं ब्रह्म परमात्मा अन्तः बहिः व्याप्य कुत्र? अखिलं जगत् व्याप्य। कुत्र व्याप्नोति? समग्रं ब्रह्मांडं व्याप्य, अर्थात सृष्ट्यां सर्वत्र परमात्मा एव व्याप्तः अस्ति। एवं अखिलं जगत् व्याप्य भासयन्, प्रकाशयन्। एषः एतदेव ब्रह्म प्रकाशते, अर्थात संपूर्णं सर्वं
यत् किमपि ब्रह्मांडं जगत् अस्ति तत्सर्वं परमात्मा एवं रीत्या प्रकाशते। इत्युक्ते यत्र सूर्यः अस्ति तत्रैव प्रविष्टः परमात्मा प्रकाशनं करोति इति नास्ति। यत्र चंद्रमाः अस्ति तत्रैव सूर्यः एषः परमात्मा प्रविष्टः प्रकाशनं करोति न। यत्र सूर्यः अस्ति तत्रापि ब्रह्म परमात्मा, यत्र चंद्रमाः अस्ति तत्रापि ब्रह्म परमात्मा, यत्र यत्र क्षुद्र तारकाणि सन्ति ब्रह्मांडे यत्र कुत्रापि तत्रापि ब्रह्म परमात्मा, यत्र पृथ्वी लोकः एतस्मिन् लोके वयं स्मः तत्रापि ब्रह्म परमात्मा, एतस्मिन् लोके अहं यत्र अस्मि तत्रापि ब्रह्म परमात्मा, क्षुद्र जन्तवः ये सन्ति तत्रापि ब्रह्म परमात्मा, यत्र किमपि न दृश्यते तत्रापि ब्रह्म परमात्मा। सर्वत्र ब्रह्म परमात्मा मात्रमेव अस्ति। परमात्मानं विहाय नान्यत् किञ्चित् विद्यते। सर्वस्य अपि ज्ञानं बोधः एतस्मात् कारणात् एव सम्भवति इति अंशं दर्शयितुम् अत्र एषः श्लोकः उक्तः। पुनः तस्यैव ब्रह्मणः स्वरूपस्य वर्णनार्थम् अग्रिमश्लोकः अस्ति। जगत् विलक्षणं ब्रह्म जगत् ब्रह्मणोऽन्यन्न किंचन ब्रह्मान्यत् भाति चेन्मिथ्या यथा मरुमरीचिका जगत् विलक्षणं ब्रह्म ब्रह्मणः अन्यत् न किंचन। ब्रह्म अन्यत् ब्रह्मान्यत् भाति चेत् मिथ्या यथा मरुमरीचिका मरुमरीचिका इव। जगत् विलक्षणं ब्रह्म ब्रह्म जगत् विलक्षणम् अस्ति। जगत् विलक्षणम् अस्ति इत्युक्ते विलक्षणम् इत्युक्ते विपरीतं लक्षणं विलक्षणं। जगतः लक्षणं किम् अस्ति? जगत् उत्पद्यते, जगत् तिष्ठति, जगत् लीयते, जगतः विनाशः भवति। जगति विद्यमानाः सर्वे पदार्थाः कीदृशाः सन्ति? जगत् उत्पद्यते इति तात्पर्यं जगतः विद्यमानाः सर्वे पदार्थाः कीदृशाः सन्ति? सर्वेषां पदार्थानाम् उत्पत्तिः अस्ति वा नास्ति? सर्वपदार्थानाम् उत्पत्तिः अस्ति। तेषां पदार्थानां नाशः अपि अस्ति वा नास्ति? नाशः अस्ति। एकैकं पदार्थम् अधिकृत्य एव जगत् अस्ति। जगत् अन्यत् किम् अस्ति? एकैकं पदार्थं स्वीकृत्य एव यथा एकैकं सदस्यं स्वीकृत्य गृहं भवति अस्ति खलु। पुरुषः वा स्त्री वा यदि एका एव विद्यते तर्हि गृहमिति न उच्यते। पुरुषः स्त्री द्वौ मिलित्वा यदा भवतः तदा गृहमुच्यते। गृहिणी गृहमुच्यते। एतस्मात् शास्त्राणि अपि तथा वदन्ति। गृहिणी गृहमुच्यते। गृहिणी अस्ति चेतेव गृहं भवति, अन्यथा गृहं न। केवलं स्त्री अस्ति चेत् गृहिणी न उच्यते। केवलं पुरुषः चेदपि गृही वा गृहिणी न उच्यते। गृहे तिष्ठति इति गृही उच्यते, परन्तु गृहस्थः इति तस्य मूलं यदर्थमस्ति तत् न सम्भवति। अतः जनं जनं कृत्वा गृहमिति भवति। गृहाणि गृहाणि कृत्वा
ग्रामः ग्रामः इति भवति। ग्रामान् ग्रामान् कृत्वा नगरम् इति अथवा देशः इति राज्यम् इति भवति। एवं सर्वाणि राज्यानि मेलयित्वा देशः भवति। सर्वान् देशान् मेलयित्वा किं भवति? ब्रह्माण्डं भवति, सृष्टिः भवति, लोकः भवति। एवं एकैकं कृत्वा एव सर्वः लोकः एतत् सर्वम् इति भवति। तत् सर्वं मिलित्वा एव जगत् इति उच्यते। जगत् इति वदामः चेत् USA भविष्यति, इंडिया न भविष्यति वा? अथवा चाइना मास्तु, किमपि मास्तु इति वक्तुमेव न शक्यते। जगत् इति वदामः चेत् केवलम् अस्माकं मनुष्याणां लोकः एव अस्ति, अन्ये लोकाः न भवन्ति। अन्ये लोकाः अपि सन्ति, ज्ञाताः अज्ञाताः सर्वेपि लोकाः जगति एव सन्ति। अतः एतत् सम्पूर्णं जगत् तथा भवति। आहत्य जगति विद्यमानाः ये सन्ति तान् अधिकृत्य एव जगत् भवति। जगति विद्यमानाः ये सन्ति ते सर्वेपि अविनाशिनः सन्ति वा अथवा नश्वराः सन्ति? नश्वराः सन्ति, सर्वेषां नाशः भवति। सर्वेषां नाशः इत्युक्ते जगतः नाशः इति स्पष्टम्। आहत्य तात्पर्यं किमस्ति? सम्पूर्णम् अपि जगत् नश्वरम्। यत् नश्वरमस्ति तस्य स्थितिः अस्ति चेतेव नश्यते। नास्ति नश्यते इति वक्तुं न शक्यते। अर्थात् अस्ति। यद् अस्ति नश्यते च इति अस्ति तद् उत्पद्यते। यद् उत्पद्यते तद् नश्यते एव। अतः जातस्य हि ध्रुवो मृत्युः इति उच्यते। एवं तात्पर्यं किमस्ति? सम्पूर्णं जगत् नश्वरम् अस्ति। सम्पूर्णं जगत् उत्पद्यते। परमात्मा अविनाशी, परमात्मा अजः। द्वयोः लक्षणं विपरीतम् अभवत्। एकैकं लक्षणम् इति दृष्टान्तमस्ति। जगतः एकमेकम् अंशमपि पश्यामः चेत् तस्य यद् लक्षणं यत् स्वरूपमस्ति तदपेक्षया परमात्मनः पूर्णतः विपरीतं लक्षणमस्ति, पूर्णतः विपरीतं स्वरूपमस्ति। अतः परमात्मा कीदृशमस्ति? जगत् विलक्षणम्। जगतः अपेक्षया विलक्षणम् इत्युक्ते जगतः विषये यत्किमपि वयं जानीमः वक्तुं शक्नुमः तदपेक्षया परमात्मा भिन्नमेव अस्ति। जगत् नश्यते, परमात्मा न नश्यते, अजः अविनाशी। जगत् उत्पद्यते, परमात्मा न उत्पद्यते। जगत् क्षणिकं, परमात्मा न क्षणिकम्। अतः सत्स्वरूपं जगत् किंचित ज्ञरूपम्, अर्थात जगति विद्यमानाः वयं सर्वे न तु सर्वज्ञाः, परमात्मा सर्वज्ञः। जगतः अपि निर्माणं परमात्मना अस्ति। अतः यस्य निर्माणं यः करोति तस्य संपूर्णं ज्ञानं यदि नास्ति चेत् सः कर्तुं न शक्नोति। घटं निर्माति घटज्ञः, पटं निर्माति पटज्ञः, गणितं जानाति गणितज्ञः, तत्तद् विषयं जानाति तज्ञः, एवं ज्ञः इति। तथा सर्वं जानाति चेत् सर्वज्ञः, सर्वज्ञः तु परमात्मा एव अस्ति। अतः जगत् विलक्षणं ब्रह्म। स्पष्टमिति ब्रह्मणः स्वरूपं ब्रह्माण्डस्य जगतः अपेक्षया सम्पूर्णं विपरीतमस्ति, विलक्षणमस्ति। पुनः जगत् विलक्षणं ब्रह्म अस्ति, परन्तु जगत् किमस्ति?
यद्यपि परमात्मनः विपरीतम् एतत् जगत् अस्ति तथापि एतत् जगत् ब्रह्मणः अन्यन्न किंचन। ब्रह्म विहाय एतत् जगत् सदृशं किमपि नास्ति। जगत् रूपेण यत् किमपि अस्ति तत् परमात्मा एव अस्ति। अर्थात अभिन्न निमित्त कारणं परमात्मा, तस्मादेव एतत् जगत्। अतः परमात्मा जगतः निर्माणार्थं पदार्थं कुतः आनयति? न कुतश्चित् स्वस्मादेव प्रकटयति। अर्थात परमात्मनि एव एतेषां पदार्थानां प्रतीतिः प्रकटयति इति। उदाहरणं यथा ऐन्द्रजालिकः भवति। ऐन्द्रजालिकः इन्द्रजालं प्रदर्शयति। यदा इन्द्रजालं प्रदर्शयति तदा तत्र एकस्मिन् स्थाने स्थित्वा किमपि किमपि दर्शयति। कुतः आनयति? स्वस्मात् एव सर्वं दर्शयति। यत् स्वस्मात् सर्वं दर्शयति तत् सर्वं किं भवति? यदि एकस्मिन् मञ्चे उपस्थितः 15 जनान् प्रकटयति, उत्पादयति, चित्राः गजाः अपि भवन्ति, अश्वाः भवन्ति, तर्हि एतस्मिन् संसारे संख्यावर्धनं न भवेत्? 10 जनाः अधिकाः भविष्यन्ति किल, तेषां रेशन् कार्ड् आवश्यकं, तेषां इलेक्शन् कार्ड् आवश्यकं, भारते चेत् आधार कार्ड् आवश्यकं, किमपि किमपि आवश्यकं भविष्यति। विदेशे चेत् तस्य कृते पुनः सर्वकारस्य चिन्ता भवति। तस्मै तस्य जीवनाय सर्वकारेण किञ्चित् चिन्ता करणीया भवति। परन्तु न किमपि। तद्वत् एव एतत् जगत् अस्ति। परमात्मनः एतत् जगत् तद्वत् एव अस्ति। अर्थात् जगत् परमात्मनं विहाय नास्ति न च संभवति। परमात्मा परमात्मनः एव एतद्। अतः ब्रह्मणः अन्यत् न किंचन। ब्रह्म विहाय अन्यत् किमपि नास्ति एव। यदस्ति तद् ब्रह्म परमात्मा एव अस्ति इत्यर्थः। इतोपि अग्रे वयम् अनन्तरं पश्यामः। हरि ओम्। पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांति। हरि ओम। श्री गुरुभ्यो नमः। हरि ओम। हरि ओम्। हाँ महोदय, आयस इत्युक्ते लौह, तस्य हाँ। प्रातिपदिकं किं महोदय? अयः अयः। अयसः भावः आयसम्। आयस अयः प्रातिपदिकम् अयः। अयः अयः। अयस् प्रातिपदिकं चेत् अयस्। अयः अयस्। प्रथमायां विभक्तौ एकवचने अयः। सकारांत शब्द अस्ति खलु महोदय? अयः सकारान्तम्। अयस् अयस् पयस् आम्। इव पयः पयस्य पयांस् यस्। परन्तु तद्धिते भवति अयसः भावः आयसः आयस्। आम्। तस्य आयस पिण्डवत्। आम् आम्। धन्यवाद। धन्यवादः स्वामी। ओम ओम ओम।